किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते प्रथमे तु हरिं विद्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत् पंचमं वेदगर्भं च षष्ठं च मधुसूदनं सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं हि जनार्दनं कृष्णमेकादशं विद्यात् द्वादशं श्रीधरं तथा द्वादशैतानि नामानि विष्णुप्रोक्तान्यनेकशः सायं प्रातः पठेन्नित्यम् तस्य पुण्यफलं शृणु चान्द्रायणः सहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः